स्वात्मस्थितः सर्वगतः समस्तव्यापारवेदी विनिवृत्तिसङ्गः प्रवृत्तिकालोऽप्यजरो वरेण्यः पायादपायात् पुरुषः पुराणः। परैरचिन्त्यं युगभारमेकः स्तोतुं वहन् योगिभिरप्यशक्यः। स्तुत्योद्यमेऽसौ वृषभो न भानुः किमप्रवेशे विशति प्रदीपः। तत्याज शक्रः शकनाभिमानं नाहं त्यजामि स्तवनानुबन्धं। स्वल्पेन बोधेन ततोऽधिकार्थं वातायनेनैव निरूपयामि। त्वं विश्वदृश्वा सकलैर्दृश्यो विद्वान् निखिलैर्वेद्यः। वक्तुं कियान् कीदृशमित्यशक्यः स्तुतिस्ततो शक्तिकथा तवास्तु। व्यापीडितं बालमिवात्मदोषैरुल्लाघतां लोकमुवापिपस्त्वं। हिताहितान्वेषणमान्द्यभाजः सर्वस्य जन्तोरसि बालवैद्यः। दाता न हर्ता दिवसं विवस्वान् नत्यश्व इत्यच्युतदर्शिताशः। सव्याजमेवं गमयत्यशक्तः क्षणेन दत्सेऽभिमतं नताय। उपैति भक्त्या सुमुखः सुखानि त्वयि स्वभावात् विमुखश्च दुःखं। सदा वदा तद्युतिरेकरूपस्तयोस्त्वमादर्श इवावभासि। अगाधताब्धिः स यतः पयोधिर्मेरोश्च तुङ्गा प्रकृतिः स यत्र। द्यावा पृथिव्योः प्रथुता तथैव व्यापत्त्वदीया भुवनान्तराणि। तवानवस्था परमार्थतत्त्वं त्वया न गीतः पुनरागमश्च। द्रष्टं विहाय त्वमद्रष्टमैषिर्विरुद्धवृत्तोऽपि समञ्जसस्त्वं। स्मरः सुदग्धो भवतैव तस्मिन् नुद्धूलितात्मा यदि नाम शम्भुः। अशीतवृन्दोपहतोऽपि विष्णुः किं गृह्यते येन भवान् जागः। स नीरजाः स्यादपरोघवान् वा तद्दोषकीर्त्यैव न ते गुणित्वं। स्वतोऽम्बुराशिर्महिमान देव स्तोकापवादेन जलाशयस्य। कर्मस्थितिं जन्तुरनेकभूमिं नयत्यमुंसा च परस्परस्य। त्वन्नेतृभावं हि तयोर्भवाब्धौ जिनेन्द्रनौ नाविकयोरिवाख्यः। सुखाय दुःखानि गुणाय दोषान् धर्माय पापानि समाचरन्ति। तैलाय बालासिकता समूहं निपीडयन्ति स्फुटमत्वदीयाः। विषापहारं मणिमौषधानि मन्त्रं समुद्दिश्य रसायनं च। भ्राम्यन्त्यहो न त्वमिति स्मरन्ति पर्यायनामानि तवैव तानि। चित्तेन किञ्चित् कृतवानसि त्वं देवः कृतश्चेतसि येन सर्वं। हस्ते कृतं तेन च गद्विचित्रं सुखेन जीवत्यपि चित्तमायः। त्रिकालतत्त्वं त्वं वैस्त्रिलोके स्वामीति सङ्ख्या नियते रमेशां। बोधाधिपत्यं प्रति न भविष्यं स्तेन्येऽपि चेद्व्याप्स्यदमूनपीदं। नाकस्य पत्युः परिकर्म रम्यं नागम्यरूपस्य तवोपकारी। तस्यैव हेतुः स्वसुखस्य भानो हृद्बिभ्रतश्छत्रमिवादरेण। क्वोपेक्षकस्त्वं क्व सुखोपदेशः स चेत् किमिच्छा प्रतिकूलवादः। क्वासौ क्व वा सर्वजगत्प्रियत्वं तन्नो यथा तथ्यमवे विजन्ते। तुङ्गात् फलं यत्तद् किञ्चनाच्च प्राप्यन् समृद्धं। तीर्थान्न धनेश्वरादेः। निरम्भसोऽप्युच्चतमादिवाद्रैर्नैकापि निर्याति धुनीपयोधेः। त्रैलोक्यसेवानियमाय दण्डं दध्रे यदिन्द्रो विनयेन तस्य। तत्प्रातिहार्य भवतः कुतस्त्यं तत्कर्मयोगाद्यदि वा तवास्तु। श्रिया परं पश्यति साधुनिः स्वः श्रीमान्न कश्चित् कृपणं त्वदन्यः। यथा प्रकाशस्थितमन्धकारस्थायीक्षते सो न तथा तमःस्थं। स्ववृद्धिनिःश्वासनिमेष भाजि प्रत्यक्षमात्मानुभवेऽपि मूढः। किञ्चाखिलज्ञेयविवर्तिबोधः स्वरूपमध्यक्षमवैति लोकः। तस्यात्मजस्तस्य पितेति देव त्वामेव गायन्ति कुलं प्रकाश्य। तेद्यापि नन्वाश्मनमित्यवश्यं पाणौ कृतं हेम पुनस्त्यजन्ति। दत्तस्त्रिलोक्यां पटुहोऽभिभूतः सुरासुरास्तस्य महान् सलाभः। मोहस्य मोहस्त्वैको विरोद्धुर्मूलस्य नाशो बलवद्विरोधः। मार्गस्त्वयैको ददृशे विमुक्तेश्चतुर्गतीनां गहनं परेण। सर्वं मया दृष्टमिति स्मयेन त्वं मा कदाचित् भुजमालुलोकः। स्वर्भानुरर्कस्य हविर्भुजोऽम्भः कल्पान्तवातुम्बुनिधिर्विघातः। संसारभोगस्य वियोगभावो विपक्षपूर्वाभ्युदयास्त्वदन्ये। अजानतस्त्वां नमतः फलं यत् तज्जानतोऽन्यन्न तु देवतेति। हरिन्मणिं काच धिया दधानस्तं तस्य बुद्ध्या वहतो न रिक्तः। प्रशस्तवाचश्चतुरः कषायैर्दग्धस्य देवव्यवहारमाहुः। गतस्य दीपस्य हि नन्दितत्वं दृष्टं कपालस्य च मङ्गलत्वं। नानार्थमेकार्थमदस्त्वदुक्तं हितं वचस्ते निशमय्य वक्तुः। निर्दोषताङ्केन विभावयन्ति ज्वरेण मुक्तः सुगमः स्वरेण। न क्वापि वाञ्छाववृते च वाक्ते काले क्वचित् कोऽपि तथा नियोगः। न पूरयाम्यम्बुधिमित्युदंशुः स्वयं हि शीतद्युतिरभ्युदेति। गुणा गभीराः परमः प्रसन्ना बहुप्रकारा बहवस्तवेति। दृष्टोऽयमन्तः स्तवनेन तेषां गुणो गुणानां किमतः परोऽस्ति। स्तुत्या परन्नाभिमतं हि भक्त्या स्मृत्या प्रणत्या च ततो भजामि। स्मरामि देवं प्रणमामि नित्यं केनाप्युपायेन फलं हि साध्यं। ततस्त्रिलोकीनगराधिदेवं नित्यं परं ज्योतिरनन्तशक्तिम्। अपुण्यपापं परपुण्यहेतुं नमाम्यहं वन्द्यमवन्दितारम्। अशब्दमस्पर्शमरूपगन्धं त्वां नीरसं तद्विषयावबोधं। सर्वस्य मातारममेयमन्यैर्जिनेन्द्रमस्मार्यमनुस्मरामि। अगाधमन्यैर्मनसाप्यलङ्घ्यं निष्किञ्चनं प्रार्थितमर्थवद्भिः। विश्वस्य पारं तमदृष्टिपारं पतिं जनानां शरणं व्रजामि। त्रैलोक्यदीक्षा गुरवे नमस्ते। यो वर्धमानोऽपि निजोन्नतोऽभूत् प्रागण्डशैलः पुनरद्रिकल्पः पश्चान्न मेरुः कुलपर्वतोऽभूत्। स्वयं प्रकाशस्य दिवानिशा वा न बाध्यता यस्य न बाधकत्वं। न लाघवं गौरवमेकरूपं वन्दे विभुं कालकलामतीतम्। इति स्तुतिं देव विधाय दैन्यात् वरं न याचे त्वमुपेक्षकोऽसि। छायातरुं संश्रयतः स्वतः स्यात् कश्छायया याचितयात्मलाभः। अथास्ति दित्सा यदि वोपरोधस्त्वय्येव सक्तान् दिश भक्तिबुद्धिं करिष्यते देव तथा कृपां मे को वात्मपोष्ये सुमुखो न सूरिः। वितरति विहिता यथा कथञ्चिज्जिनद्विनताय मनीषितानि भक्तिः त्वयि विषया पुनर्विशेषात् दिशति सुखानि यशोधनञ्जयं च। दिशति सुखानि यशोधनञ्जयं च। दिशति सुखानि यशोधनञ्जयं च। इति विषापहारस्तोत्रं पूर्णम्।